ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಚಂದ್ರಗ್ರಹಣ ಮತ್ತು ಫಾಲ್ಗುಣ ಹುಣ್ಣಿಮೆ ಇವತ್ತು ಒಟ್ಟಿಗೆ ಬಂದಿದೆ. ಈ ಚಂದ್ರಗ್ರಹಣ ಭಾರತದಲ್ಲಿ ಕಂಡುಬರುವುದಿಲ್ಲ. ಆದ್ರೆ ಇವತ್ತು ಚಂದ್ರದೇವರ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ 5000 ಪಟ್ಟು ಹೆಚ್ಚು ಫಲ ಸಿಗ್ತದೆ. ಯಾಕಂದ್ರೆ ಗ್ರಹಣ ಕಾಲದಲ್ಲಿ ಕೇಳಿದ ಮಂತ್ರಗಳು ನಾವು ಯೋಚಿಸಿದಕ್ಕಿಂತ ಹೆಚ್ಚು ಫಲ ಕೊಡ್ತದೆ. ಈ ಶಕ್ತಿಶಾಲಿ ಚಂದ್ರ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಕೇಳಿದ್ರೆ ನಿಮ್ಗೆ ಭವಿಷ್ಯತ್ತಿನಲ್ಲಿ ಕೂಡ ಈ ಮಂತ್ರದ ಫಲ ಸಿಗ್ತದೆ ಅಂತ ಮಂತ್ರದಲ್ಲೇ ಹೇಳಿದ್ದಾರೆ. ಈ ಮಂತ್ರ ಶೀಘ್ರದಲ್ಲಿ ಕಾರ್ಯಸಿದ್ಧಿ ಮಾಡ್ತದೆ, ಭಯನಾಶ ಮಾಡ್ತದೆ. ಅಹೋರಾತ್ರ ಅಂದರೆ ನಾವು ಈ ಜೀವನದಲ್ಲಿ ಮಾಡಿದ ಪಾಪಗಳನ್ನೆಲ್ಲ ಈ ಮಂತ್ರ ನಾಶ ಮಾಡ್ತದೆ. ಮತ್ತು ಈ ಚಂದ್ರ ಮಂತ್ರ ಇವತ್ತು ಕೇಳಿದ್ರೆ ಮಹಾಪುಣ್ಯ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮುಂಚೆ ಇವತ್ತು ಏನನ್ನು ಮಾಡಿದ್ರೆ ನಮ್ಗೆ ಜೀವನ ಪೂರ್ತಿ ಸಹಾಯವಾಗ್ತದೆ ಅಂತ ತಿಳ್ಕೊಳ್ವ. ಇವತ್ತು ಪಕ್ಷಿಗಳಿಗೆ ಅನ್ನ ಹಾಕಿದ್ರೆ ಮತ್ತು ಹಸುಗಳಿಗೆ ಆಹಾರ ತಿನ್ಸಿದ್ರೆ ಎಷ್ಟೋ ಪಟ್ಟು ಹೆಚ್ಚು ಪುಣ್ಯ ಫಲ ಸಿಗ್ತದೆ. ಈ ದಿನ ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿದ್ರೆ ದುಷ್ಟಶಕ್ತಿಗಳಿಂದಲೂ ಕೂಡ ಮುಕ್ತಿ ಸಿಗ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮುಂಚೆ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಇದು 2024ರ ಎಷ್ಟನೇ ಚಂದ್ರಗ್ರಹಣ? ಎ ನಾಲ್ಕನೇ ಚಂದ್ರಗ್ರಹಣ, ಬಿ ಮೂರನೇ ಚಂದ್ರಗ್ರಹಣ, ಸಿ ಮೊದಲನೇ ಚಂದ್ರಗ್ರಹಣ, ಡಿ ಎರಡನೇ ಚಂದ್ರಗ್ರಹಣ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಚಂದ್ರಗ್ರಹಣ ವಿಶೇಷ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಚಂದ್ರಾಯ ನಮಃ" ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನ ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पटदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठदानेव नश्यति। द्विजराजो महापुण्यास्तारापतिर्विशेषतः। ಧನ್ಯವಾದಗಳು.